केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। राष्ट्रीय संस्कृत संस्थानस्य मुक्तस्वाध्यायपीठस्य ध्वनिपाठे स्वागतम्। विषयः साहित्यदर्पणस्य द्वितीयः परिच्छेदः, पञ्चमः ध्वनिपाठः। एतावत्पर्यन्तं वयं तिस्रः शक्तयः काः, तासु अभिधा इत्युक्ते का, लक्षणा इत्युक्ते का इति च ज्ञातवन्तः। इदानीं लक्षणायाः विषये इतोपि विस्तररूपेण ज्ञानं प्राप्तव्यम् अस्ति। तर्हि वयं लक्षणायाः अङ्गीकारे हेतुत्रयं किम् इति ज्ञातवन्तः। किं हेतुत्रयं? मुख्यार्थबाधः, मुख्यार्थलक्ष्यार्थयोः सम्बन्धः, रूढिप्रयोजनयोः अन्यतरत् इति हेतुत्रयं लक्षणायाः अङ्गीकारे विद्यते। तर्हि तस्य उदाहरणमपि दृष्टं। रूढेः उदाहरणं भवति कलिङ्गसाहसिकः इति, प्रयोजनस्य उदाहरणं भवति गङ्गायां घोषः इति। तर्हि मूलग्रन्थः किञ्चित् द्रष्टव्यः। पश्यतु, मूलग्रन्थस्य अन्तिमभागे इत्युक्ते मुख्यार्थबाधे तद्योगे यान्योर्थः प्रतीयते इति कारिका अनन्तरं या खण्डिका वर्तते, पैराग्राफ्, तस्याः कारिकायाः अन्तिमभागे अस्ति पूर्वत्र हेतुरूढिः। हेतुरूढिः इति अस्ति। हेतुः इति भवेत्। हेतुः इत्युक्ते कारणम् इति, परन्तु हेतुः इति स च व्याकरणस्य विषयः। ढलोपे पूर्वस्य दीर्घोणः इति कृत्वा उकारस्य दीर्घः भवति। पूर्वत्र हेतुः इति अस्तु। पूर्वत्र हेतुरूढिः, उत्तरत्र तु गङ्गायां घोषः इत्यत्र शीतत्वा पावनत्वादि अतिशयः प्रयोजनम् इत्युच्यते इति। एवञ्च तर्हि कलिङ्गसाहसिकः इत्यत्र प्रयोजनं नास्ति, केवला रूढिः अस्ति। गङ्गायां घोषः इति स्थाने तु प्रयोजनम् अस्ति। तद् किं प्रयोजनं? शीतत्व पावनत्वादि अतिशयः प्रयोजनम् इति वदति। अत्र तर्हि लक्षणायाः सामान्यपरिचयः समाप्तः। अग्रिमवाक्यमस्ति केचित्तु कर्मणि कुशलः इति रूढा उदाहरन्ति इति। मूलग्रन्थे पश्यन्तु, तथैव अस्ति। अत्र पुनः काव्यप्रकाशकारस्य मम्मटस्य मतखण्डनम् अस्ति। मम्मटाचार्यः विश्वनाथात् पूर्वं साहित्यदर्पणस्य रचनायाः पूर्वं काव्यप्रकाशं रचितवान्। तत्र काव्यप्रकाशे लक्षणायाः उदाहरणं किम् इति शङ्कायां सत्याम् एकम् उदाहरणं ददाति। किं तदुदाहरणं? कर्मणि कुशलः इति। सः तत्र ग्रन्थे कथं प्रतिपादयति इत्यस्माभिः ज्ञातव्यम्। तदानीं खण्डनमपि ज्ञायते। तर्हि सः इत्युक्ते मम्मटाचार्यः काव्यप्रकाशे कर्मणि कुशलः इति वाक्यं लक्षणायाः उदाहरणम् इति कथयति। तदनन्तरं लक्षणायाः उदाहरणम् उक्त्वा सः इत्युक्ते मम्मटाचार्यः कर्मणि कुशलः इत्यत्र कथं लक्षणा वर्तते इत्यपि प्रतिपादयति। वस्तुतः कुशलशब्दस्य चतुरः इति अर्थः वयं जानीमः, परन्तु सः अर्थः शब्दशक्त्या आगतः कथं न आगतः। कुशान् लाति इति कुशलः इति। लाति इत्युक्ते आनयति इति। ला दानादानयोः इति धातुः अस्ति, तेन लातिः लाति इति रूपं भवति। लाति इत्युक्ते आनयति इत्यर्थः। कुशः इत्युक्ते दर्भः इत्यर्थः।
एवं तर्हि कुशान लाति इति प्रयोगे कुशलः इति रूपं भवति। तर्हि इदानीं कुशलः इत्युक्ते कः? वाच्यार्थः, अभिधेयः, सङ्केतितः अर्थः। कुशल इति शब्दस्य उच्चारणानन्तरं कः अर्थः ज्ञायेत इति ईश्वरस्य इच्छा अस्ति। यः कुशान् आनयति, दर्भान् आनयति, सः पुरुषः ज्ञातव्यः इति सङ्केतितार्थः अस्ति। किमर्थं? कुशान् लाति इति कुशलः। तर्हि कर्मणि कुशलः इत्युच्यते। दर्भग्रहणं यः करोति तस्य एव कुशलः इति नोच्यते। कश्चन बहु सम्यक्तया पाकं करोति चेत् सोऽपि पाके कुशलः इत्युच्यते। सः तु दर्भं कदापि न दृष्टवान् अपि, अस्मिन् जन्मनि दर्भानेव न दृष्टवान्, तादृशः अपि कुशलः इति कथ्यते। तर्हि तत्र मुख्यार्थबाधः जातः। तर्हि लक्षणा स्वीकरणीया। लक्षणा स्वीकरणीया चेत् सम्बन्धः आवश्यकः। अत्र कः सम्बन्धः? चिन्तनीयं। कुशाः दर्भाः कथं भवन्ति? शिताः भवन्ति। शिताः इत्युक्ते तीक्ष्णाः। स्पृशामः चेत् हस्तस्य छेदः भवति, रक्तं निस्सरति हस्तात्। अतः दर्भाणां ग्रहणे, दर्भाणाम् आनयने विशिष्टं चातुर्यम् अपेक्षते। दर्भाणां ग्रहणे यादृशं चातुर्यं वर्तते तादृशमेव चातुर्यं पाककर्मणि एतस्य वर्तते, अन्यस्य पुरुषस्य इति कृत्वा सः पाके कुशलः इत्युच्यते। तर्हि इदं किं जातं? मुख्यार्थबाधः जातः। सम्बन्धः इदानीम् उक्तः। कः सम्बन्धः? सादृश्यं सम्बन्धः। यथा दर्भग्रहणे चातुर्यम् अपेक्षते तद्वदेव चातुर्यं पाककर्मणि एतस्य पुरुषस्य अस्ति इति कृत्वा सादृश्यं सम्बन्धः। विवेचकत्वम् इत्यपि वक्तुं शक्यते। विवेचनम् इत्युक्ते दर्भः कुत्र ग्रहणीयः इति विवेचनं। पाककर्मणि अपि तथैव। जलं कदा स्थापनीयं, कदा सर्षपः जले स्थापनीयः, कदा तण्डुलः स्थापनीयः, कथं दर्वी चालनीया इत्यादिकं ज्ञानं यस्य अस्ति तस्य एवं सम्बन्धः जातः। रूढिप्रयोजनयोः अन्यतरत् अपेक्षते। रूढिः अस्ति इति मम्मटाचार्यः वदति। एवं कुशलशब्दस्य प्रयोगः विवेचकाः अथवा यः विवेकवान् अस्ति तस्मिन् प्रयोगस्य रूढिः अस्ति, प्रसिद्धवृद्धव्यवहारः अस्ति इति कृत्वा अत्र लक्षणा आश्रयणीया इति। परन्तु विश्वनाथाचार्यः इदं न अङ्गीकरोति। किमर्थम्? अत्रापि लक्षणा नास्ति, अभिधा एव, ईश्वर इच्छा एव इति वदति। तद् कथम् इति अस्माभिः सम्यक्तया द्रष्टव्यम्। यतोहि साहित्यदर्पणः खलु पठ्यते। साहित्यदर्पणे एतस्य खण्डनं कृतवान् अस्ति। कर्मणि कुशलः इत्यस्य लक्षणया बोधः न भवति इति विश्वनाथः वदति। तत् कथम् इति ज्ञातव्यम्। तस्यापि विश्वनाथः किञ्चन उदाहरणं ददाति। किं तदुदाहरणं? गौष्येते इति। इदानीं कुशलशब्दः किञ्चित् पार्श्वे स्थापनीयः, दूरे न स्थापनीयः, पुनः सः शब्दः आनेतव्यः, अतः पार्श्वे स्थापनीयः, न विस्मर्तव्यम्। गोशब्दस्य विषये चिन्तनं करणीयम्। तर्हि गौः इत्युक्ते कः? जानीमः वयं, धेनुः वा वृषभः वा गौः भवितुम् अर्हति। शास्नादिमत् पदार्थः गौः इति। तर्हि सः शब्दः कथम् उत्पन्नः व्याकरणदृष्ट्या? व्याकरणे उणादिसूत्राणि इति सन्ति। पाणिनीयव्याकरणे तत्र किञ्चन सूत्रमस्ति, गमेः डोः इति। तेन गमधातोः डोस् प्रत्ययेन गोशब्दः निष्पन्नः। गमधातुः इत्युक्ते
कमलृगतौ इति गमनार्थकः धातुः। तर्हि गौः इत्यस्य अर्थः व्युत्पत्तिलभ्यः अर्थः। व्युत्पत्तिः इत्युक्ते पदस्य व्याकरणदृष्ट्या चिन्तनं कुर्मः चेत् कः अर्थः निश्चरति? गौः इत्यस्य गच्छति इत्यर्थः भवति। तर्हि गौः गच्छति सम्यक् अस्ति। गौः किं सर्वदा अपि गच्छन् एव भवति वा अथवा गच्छन्ती एव भवति वा? तथा कोऽपि नियमः नास्ति खलु। गौः तिष्ठति, गौः शेते, शेते इत्युक्ते शयनं करोति, तदपि सम्भवति। तदानीं गोशब्दस्य अथवा गौः अयम् इति वक्तुं न शक्यते। किमर्थं? गोशब्दस्य तु व्युत्पत्तिलभ्यः अर्थः कः अस्ति? यः गच्छति स एव। तर्हि यः शेते सः कथं गौः भवितुम् अर्हति? तदानीं यथा स्थितिः कुशलशब्दस्य तद्वदेव स्थितिः गोशब्दस्य अपि सम्पन्ना। तर्हि इदानीं विश्वनाथः वदति पदार्थानां प्रवृत्तिनिमित्तं द्वयम् अस्ति, इत्युक्ते सङ्केतितार्थः द्विधा भवितुम् अर्हति। कथं? व्युत्पत्तिलभ्यः अर्थः कश्चन, पुनः प्रवृत्तिलभ्यः अर्थः कश्चन इति। व्युत्पत्तिलभ्यः इत्युक्ते पाचकः, पाकं करोति इति पाचकः, स एव अर्थः प्रसिद्धः अस्ति। प्रवृत्तिलभ्यः इत्युक्ते गौः, कुशलः इत्यादि पदेषु यथा अस्ति तथा। वस्तुतः शब्दं पश्यामः चेत् व्याकरणदृष्ट्या सः अर्थः न निस्सरति, परन्तु कुशलशब्दस्य चतुरः इत्यस्मिन् अर्थे प्रयोगः सामान्यः सञ्जातः, तत्र बाधः एव नास्ति। गोशब्दस्य कास्नादिमत् पिण्डरूपे अर्थे प्रयोगः सामान्यः संवृत्तः, तत्र पुनः मुख्यार्थबाधः नास्ति। इतोपि स्पष्टतया वक्तव्यं चेत् कस्यचित् नाम क्षीरसागरभट्टः इत्यस्ति इति चिन्तयामः, परन्तु तस्य गृहे एका अपि धेनुः न भवति, बहु दारिद्र्यं भवति, दुग्धं सः द्रष्टुमपि न शक्नोति, तादृशः दरिद्रः सः। तथापि नाम किम् अस्ति? क्षीरसागरभट्टः इति। क्षीरसागरभट्टम् आह्वय इत्युक्ते आदौ मुख्यार्थस्य प्रतीतिः, तदनन्तरं मुख्यार्थस्य बाधः, एवं सर्वं भवति वा? नास्ति किल। क्षीरसागरभट्टः इत्युक्ते साक्षात् वयं सा व्यक्तिः इति अर्थं जानीमः। तत्र लक्षणा नास्ति, केवलम् अभिधा। तद्वत् कुशलशब्दे अपि गोशब्दे अपि इति वदति। एवं कुशलशब्दस्य अर्थः वाच्यार्थः एव प्रवृत्तिलभ्यः, न तु लक्ष्यार्थः। तर्हि कुशलशब्दतः चतुरः इति यः अर्थः विद्यते अथवा यः अर्थः लभ्यते, एवम् अर्थे शक्तिः का? अभिधा शक्तिः। परन्तु गङ्गायां घोषः इत्यत्र गङ्गायाम् इति पदेन गङ्गातटम् इत्यर्थस्य उपस्थितौ शक्तिः का? लक्षणा शक्तिः इति भेदः। अत्र विषयः अवगन्तव्यः। कर्मणि कुशलः इत्यस्य खण्डनं कृतम् अस्ति। कथं तद् खण्डनं कृतम् अस्ति तदपि विवृतं, तदपि मनसि स्थापनीयम्। एवं तर्हि लक्षणायाः विषये प्राथमिक अंशाः समाप्ताः। इदानीं लक्षणायाः भेदाः द्रष्टव्याः। आदौ तावत् भेदद्वयं लक्षणायाः। कथं? रूढिमूला लक्षणा, प्रयोजनवती लक्षणा इति। तस्य उदाहरणम् अपि अस्माभिः दृष्टम् अस्ति। रूढिमूलायाः लक्षणायाः उदाहरणं किं? कलिङ्गः साहसिकः इति एकं। बहूनि उदाहरणानि सन्ति, एकैकम् उदाहरणम् अत्र प्रदर्श्यते।
प्रयोजनवती लक्षणायाः उदाहरणं किं? गङ्गायां घोषः इति। तर्हि इयं लक्षणा पुनः उपादानलक्षणा लक्षणलक्षणा इति द्विधा विभक्ता भवति। तर्हि आदौ इदानीम् उपादानलक्षणायाः लक्षणं द्रष्टव्यम्, उदाहरणम् अवलोकनीयम्। मुख्यार्थस्येतराक्षेपो वाक्यार्थेऽन्वयसिद्धये स्यादात्मनोऽप्युपादानात् एषोपादानलक्षणा इति उपादानलक्षणायाः लक्षणं साहित्यदर्पणे उक्तं, मूलग्रन्थे अवलोकनीयम्। इयमेव कारिका अस्ति। मुख्यार्थस्य इतराक्षेपः वाक्यार्थे अन्वयसिद्धये स्यात् आत्मनः अपि उपादानात् एषा उपादानलक्षणा, एषा उपादानलक्षणा इति पदच्छेदः। कारिकां पश्यामः चेत् किमपि न अवगम्यते इति भासेत, परन्तु अत्यन्तं सरलम् अस्ति। अहं वदामि, श्रद्धया श्रोतव्यम्। मुख्यार्थः इत्युक्ते वाच्यार्थः, इतराक्षेपः, इतरः इत्युक्ते अत्र लक्ष्यार्थ आक्षेपः, मुख्यार्थस्य लक्षणा आक्षेपः वाक्यार्थे अन्वयसिद्धये। किमर्थम् आरोपः आक्षेपः? वाक्यार्थे अन्वयसिद्धये। स कीदृशः आक्षेपः? स्यात् आत्मनोऽप्युपादानात्, आत्मनः मुख्यार्थस्य अपि उपादानात् एषा उपादानलक्षणा इति। इदानीमपि नावगतम्? अस्तु, चिन्ता नास्ति। वयं पश्यामः उदाहरणं दृष्ट्वा पुनः लक्षणं पठिष्यामः, तदानीं स्पष्टं भविष्यति। किमुदाहरणमस्ति? श्वेतो धावति इति। अश्वं दृष्ट्वा कश्चन वदति किमिति? श्वेतो धावति अथवा अश्वश्वेतो धावति इति। गुणगुणिनोः समवायसम्बन्धः भवति, अग्रे उच्यते, इदानीं मास्तु। तर्हि श्वेतो धावति इति श्रवणात् अस्माकं मनसि कः अर्थः उपस्थितः भवति? श्वेतवर्णः धावति इति। किं श्वेतवर्णः धावितुं शक्नोति वा इति चिन्तनं प्रवर्तते। श्वेतवर्णस्तु धावितुं न शक्नोति। तर्हि श्वेतवर्णयुक्तः कश्चन धावेत्। अत्र अनन्तरं विचारे कृते श्वेतो धावति इत्यस्य श्वेतवर्णीयः अश्वः धावति इत्यर्थः लक्ष्यते। तर्हि मुख्यार्थः श्वेतवर्णः धावति इति, तस्य बाधः जातः। कथं? श्वेतवर्णः धावितुं न शक्नोति इति। तदनन्तरं सम्बन्धः द्रष्टव्यः। कः सम्बन्धः? गुणगुणिनोः समवायः इत्युक्तवान्। समवायः इति सम्बन्धः अत्र, अथवा आश्रयीभावः सम्बन्धः। श्वेतवर्णः अश्वम् आश्रित्य तिष्ठति, अतः अश्वः आश्रयी भवति, श्वेतवर्णः आश्रयः भवति इति कृत्वा आश्रयीभावः सम्बन्धः। रूढिप्रयोजनयोः अन्यतरत् अपेक्षते, अत्र रूढिः अस्ति इति स्वीक्रियते। तर्हि श्वेतवर्णीयः अश्वः धावति इत्यर्थः सिद्धः। इदानीं पुनः अस्माकम् उपादानलक्षणायाः लक्षणं द्रष्टव्यम्। किं लक्षणं? मुख्यार्थस्येतराक्षेपः। मुख्यार्थस्य श्वेतवर्णः धावति इत्यस्य इतराक्षेपः श्वेतवर्णः धावति इत्यस्य मुख्यार्थस्य श्वेतवर्णीयः अश्वः धावति इति इतराक्षेपः वाक्यार्थे अन्वयसिद्धये, वाक्यार्थे अन्वयः भवतु इति कृत्वा स्यात् आत्मनोऽप्युपादानात्, आत्मनः मुख्यार्थस्य श्वेतवर्णरूपस्य अर्थस्य
यदा श्वेतवर्णीयः अश्वः धावति तदानीं वर्णः अपि धावति, वर्णः अपि गच्छति, श्वेतवर्णः अपि गच्छन्निव भासते। एवम् आत्मनः अपि उपादानात् एषोपादानलक्षणा, उपादानलक्षणायाः इदं लक्षणम् इदानीं ज्ञातम्, उदाहरणमपि अवलोकितम्। एतद्विषये इतोपि पठनीयम् अस्ति, तद्वयम् अग्रे पठिष्यामः। मधुरभाषा संस्कृतं, मृदुलभाषा संस्कृतं, मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्।